येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ विहान अस्ति वा? आं सर् अस्मि। द्वितीयाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। हम द्वितीयपादमिति उक्तवान्, भवान् प्रथमपादमिति वदति। पुनः वदतु। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः द्वितीयः पादः। पुनः वदतु। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः। पूर्वापरा पूर्वापराधर उत्तरम् उत्तरम् एकदेशिना एकदेशिन दृश्यते वा? आं सर् इदानीं दृश्यते। पूर्वापरा पूर्वापर वदतु। पूर्वापराधरोत्तरम् एकदेशिना एकाधिकरणे अर्धन्नपुंसकम् द्वितीय तृतीय चतुर्थ तुर्याणि तुर्याणि अन्यतरस्याम् प्राप्तापन्ने च द्वितीयया कालाः परिमाणिना नञ् ईषदकृता ईषदकृता षष्ठी याजकादिभिश्च न निर्धारणे पूरणगुणसुहितार्थ सदव्यय तव्यसमानाधिकरणेन तेन च पूजायाम्
तेन च पूजायां तेन च पूजायाम् अधिकरणवासिना च अधिकरणवाचिना च अधिकरणवाचिना च कर्मणि च कर्मणि च कर्मणि च त्रिजकाभ्यां कर्तरि त्रिजकाभ्यां कर्तरि त्रिजकाभ्यां कर्तरि कर्तरि च कर्तरि च कर्तरि च नित्यं क्रीडाजीविकयोः नित्यं क्रीडाजीविकयोः नित्यं क्रीडाजीविकयोः कुगतिप्रादयः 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 उपपदमतिं उपपदमतिम् उपपदमतिम् अमैवाव्ययेन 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 तृतीया प्रभृतीन् तृतीया प्रभृतीनि तृतीया प्रभृतीनि अन्यतरस्याम् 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 त्वाच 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 शेषो बहुव्रीहिः शेषो बहुव्रीहिः शेषो बहुव्रीहिः अनेकमन्यपदार्थे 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 सङ्ख्यया संख्यया संख्यया अव्ययासन्न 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 अदूराधिक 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 सङ्ख्यासङ्ख्येये संख्यासङ्ख्येये संख्यासङ्ख्येये दिङ्नामान्तराले दिङ्नामान्यन्तराले दिङ्नामान्यन्तराले तत्र तेनेदमिति तत्र तेनेदमिति तत्र तेनेदमिति स्वरूपे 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 तेन सहेति तुल्ययोगे तेन सहेति तुल्ययोगे तेन सहेति तुल्ययोगे चार्थे द्वन्द्वः चार्थे द्वन्द्वः चार्थे द्वन्द्वः उपसर्जनं पूर्वम् उपसर्जनं पूर्वम् उपसर्जनं पूर्वम् राजदन्तादिषु परम् राजदन्तादिषु परम् राजदन्तादिषु परम् द्वन्द्वेघि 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 अजाद्यदन्तम् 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 अल्पाच्तरम् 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 सप्तमी विशेषणे सप्तमी विशेषणे बहुव्रीहौ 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 निष्ठा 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 वाहिताग्न्यादिषु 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 कडार कडाराः कर्मधारये कडाराः कर्मधारये पूर्वापराधरोत्तरम् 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 तृतीया प्रभृतीनि अष्टादश तृतीया प्रभृतीनि अष्टादश तृतीया प्रभृतीन्यष्टादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः
इति पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये द्वितीयः पादः We will practice some chanting. We will start with fourth pada of first chapter. People willing to chant fourth pada of first chapter, please raise your hand. First adhyaya. First adhyaya, chaturtha pada. Chant or whatever. Amritavalli Venkata Krishnan. Unable to hear Amritavalli. Mohini. I can do Parayanam. You can do Parayanam. Um, But fourth pada of first chapter. First, okay. Depending on how you tell. Okay. We will do Prathama Adhyaya Chaturtha pada. Okay. Mm-hmm. अथ पाणिनीयसूत्रपाठे प्रथमाध्याये चतुर्थः पादः आकदारादेकसंज्ञा विप्रतिषेधे परं कार्यं युस्त्र्याख्यो नदी संस्थानावस्त्री वामिनीति रस्वश्च शेषोऽध्यासखी पतिस्समास एव षष्ठीयुक्तश्छन्दसि वा रस्वं लघु संयोगे गुरु दीर्घं च यस्मात् प्रत्यय विधिस्तदादि प्रत्ययेऽङ्गं सुप्तिं तं पदं नः सुप्तिङन्तं पदं नक्यें सिति च स्वादिष्व सर्वनामस्थाने यचीभं तसौ मत्वर्थे अयस्मयादीनि छन्दसि बहुषु बहुवचनं बहुवचनं धन्यवादः विशालं कृष्णन् राम महोदय बहुषु बहुवचनं द्वेकयोर्द्विवचनेकवचने कारके ध्रुवमपाये पादानं भीत्रार्थानं भयहेतुः पराजेरसोडः वारणार्थानामीप्सितः अन्तर्तौ येन दर्शनामिच्छति आख्यातोपयोगे जनिकर्तुः प्रकृतिः भुवः प्रभवः कर्मणा प्रैतिसम्प्रदानं कृत्यार्थानं प्रीयमानः श्लाघन् हुंस्ताशपां दीप्स्यमानः दारेरुत्तमर्णः स्पृहेरीप्सितः कृदद्रुः कृदद्रुहेष्यासूयार्तानां यं प्रतिकोपः कृतद्रुहेरुपसृष्टयोः कर्म रादीक्षयोर्स्य विप्रश्नः प्रत्याङ्ग्यां श्रुवपूर्वस्य कर्ता अनुप्रतिगृणश्च साधकतमं करणम् इव
महोदय धन्यवादाः। धन्यवादः महोदय। रामकृष्ण शास्त्री। नमः सर्वेभ्यः। साधकतमं अनुप्रतिगृणश्च साधकतमं करणं दिवः कर्म च परिक्रयणो सम्प्रदानमन्यतरस्याम् आधारोऽधिकरणम् अधिशींस्थासां कर्म अभिनिविशश्च उपान्वध्यां वसः कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् अकथितं च गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मकाणामणि मणिकर्तासनौ गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मकाणामणिकर्तासनौ हुर्कुरोरन्यतरस्यां स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च प्राग्रीश्वरान्निपाताः चादयो सत्त्वे प्रादयः उपासर्गाः क्रियायोगे क्षम्यताम् उपसर्गाः क्रियायोगे गतिश्च चिडाचश्च। धन्यवादाः महोदय। श्रूयते वा? धन्यवादाः। धन्यवादाः महोदय। नमस्कारः। सम्यक् उक्तं भवद्भिः। अतीव समीचीनतया उक्तम्। अग्रे अहं पृच्छामि। साई स्मृति। राम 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 राम। गतिश्च पूर्यादि। गतश्च उर्यादिच्विडाचश्च दीर्घ उकार पूर्यादि। पूर्यादिच्विडाचश्च अनुकरणं चानिति परम् आदरानदरयोः सदसति भूषणेलम् अन्तरपरिग्रहे कणे मनसि श्रद्धा प्रतीघाते पुरोव्ययम् अस्तं च अच्छगत्यर्थवदेषु अदोनुपदेशे तिरोन्तर्धौ विभाषा क्रिञि उपाजेन्वाजे साक्षात् प्रभृतीनि च अनत्याधान उरसि मनसि मध्ये पदे निवचने च नित्यं हस्ते पाणावुपयमने प्राध्वं बन्धने जीविकोपनिषदावौपम्ये ते प्राग्धातोः छन्दसि परेऽपि। धन्यवादाः। शुभलक्ष्मी गंगाधरन। नमस्ते गुरुजी। छन्दसि परे अपि व्यवहिताश्च कर्म प्रवचनीयाः अनुर्लक्षणे तृतीयार्थे हीने अपोदिके च अपपरौ वर्जने अपपरिवर्जने आङ्मर्यादावचने। श्रूयते वा? उपोधिके च
उपोदिके च अपपरिवर्जने अग्रे ओके अहं मम वाच श्रूयते वा पुनः अपपरिवर्जने आङ्मर्यादावचने लक्षणे तम्भूताख्यान भागवीप्सासु प्रतिपर्यनवः वेरी गुड अनवः अग्रे लक्षणे तम्भूताख्यान ध्वनिं न कृतवान् गीर्वाणी भगिनी नमस्कारः महोदय। अभिरभागे तस्मात् वदतु अभिरभागे प्रतिनिधिप्रतिदानयोः अधिपरि अनर्धकौ सुःपूजायाम् अतिरतिक्रमणे च अपि पदार्थसम्भावनान्वसर्ग गर्हासमुच्चयेषु अधिरीश्वरे महोदय अपि पदार्थसम्भावनान्व अपि पदार्थसम्भावनान्वसर्ग गर्हासमुच्चयेषु उत्तमम् अधिरीश्वरे विभाषा कृञि लः परस्मैपदं तङानावात्मने पदं तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः तान्येकवचन द्विवचन बहुवचनान्येकशः सुपः विभक्तिश्च युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः प्रहासे च मन्योपपदे मन्यतरे क्षम्यतां प्रहासे च मन्योपपदे मन्यतेरुत्तम एकवच्च अस्मद्युत्तमः शेषे प्रथमः परः सन्निकर्षः संहिता विरामोऽवसानम् आकडारात् बहुषु अनुप्रतिगृण उर्यादिच्छन्दसि गोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये चतुर्थपादः। नमस्कार धन्यवादः महोदय। श्रीकुमारी नमस्ते महोदय, श्रूयते वा? श्रूयते। आकडारादेका संज्ञा विप्रतिषेधे परं कार्यं यूस्त्र्याघ्यौ नदी। वदतु। I can't see the screen, sir. Just move. ओके पुस्तकं नास्ति वा भवत्याः? पुस्तकमपि भवितव्यम्। Okay. No, I don't have the book, sir. नेयं वंस्थाना वस्त्री वामी नीति ह्रस्वश्च शेषोऽघ्यसखी पतिः समास एव षष्टियुक्तच्छन्दसि वा ह्रस्वं लघु। दीर्घञ्च यस्मात् प्रत्यवधिस्तदादि प्रत्यय संयोगे गुरु दीर्घञ्च यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गं सुप्तिङन्तं पदं नः के सिति च स्वादिष्व सर्वनामस्थाने। यचिभं तसौ मत्वर्थे अयस्मयादीनि छन्दसि बहुषु बहुवचनं द्वयोकयोर्द्विवचनैकवचने कारके पुनः वदतु। द्वयेकयोर्द्विवचनैकवचने एकनिमिषं तत्र द्विवचनैकवचने एकयोर्द्विवचनैकवचने द्विएकयोर्द्विवचनैकवचने। अस्तु वदतु, प्रयत्नं करोतु। एकयोर्द्विवचनैकवचने। अग्रे
द्वे कारके ध्रुवमपाये पादानं भीत्रार्धानां भयहेतुः पराजेरसोढः वारणार्थानामीप्सितः अन्तर्धौ येन दर्शनमिच्छति आख्यातोपयोगे जेनिकर्तुः प्रकृतिः भुवप्रभवः कर्मणायमभिप्रैति स सम्प्रदानं रुच्यर्थानां प्रीयमाणः श्लाघन् पुंस्था शपाप्नीप्स्यमानः धारेरुत्तमर्णः स्पृहेरीप्सितः क्रुधद्रुहेर्ष्यासूयार्धानायं प्रतिकोपः क्रुधद्रुहोरुपसृष्टयोः कर्म राधीक्ष्योर्यस्य विप्रश्नः प्रत्यङ्भ्यां श्रुवः पूर्वस्य कर्ता प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता अनुप्रतिगृणश्च साधकतमं करणं धन्यवादाः धन्यवादः भाग्यलक्ष्मी दिव कर्म च परिक्रयणे संप्रदानमन्यतरस्याम् आधारोऽधिकरणम् अधिशिंस्थासपां कर्म अभिनिविशश्च उपान्वध्वाङ्वसः कर्तुरीप्सिततमं कर्म तथा युक्तञ्चानीप्सितम् अकथितञ्च गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणामणिकर्ता सणौ हृक्रोरन्यतरस्यां स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च प्राग्रीश्वरान्निपाताः चादयो सत्त्वे प्रादयः उपसर्गाः क्रियायोगे गतिश्च ऊर्यादिच्विडाचश्च अनुकरणञ्चानिति परम् आदरानादरयोः सदसति भूषणेलम् अन्तरपरिग्रहे कणे मनसि श्रद्धा प्रतिघाते पुरोव्ययम् अस्तञ्च अच्छगत्यर्थवदेषु अदोनुपदेशे तिरोऽन्तर्धौ विभाषाकृञि उपाजेन् बाजे साक्षात् प्रभृतीनि च अनन्याधान उरसि मनसि मध्ये पदे निवचने च नित्यं हस्ते पाणावुपयमने प्राध्वं बन्धने जीविकोपनिषदावौपम्ये ते प्राग्धातोः छन्दसि परेऽपि व्यवहिताश्च कर्म प्रवचनीयाः अनुर्लक्षणे तृतीयार्थे हीने उपोधिके च अपपरिवर्जने आङ्मर्यादावचने लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः धन्यवादाः भागे प्रतिनिधिप्रतिदानयोः अधिप धन्यवादाः भगिनी अनर्थकौ क्षम्यतां महोदय धन्यवादाः अस्तु धन्यवादः अरुण कुमार महोदय महोदय अभिरभागे प्रतिनिधिप्रतिदानयोः अधिपरि अनर्थकौ सुःपूजायाम् अतिरतिक्रमणे च अपि पदार्थसम्भावनान्वसर्गगर्हासमुच्चयेषु अधिरीश्वरे अपि पदार्थसम्भावनान्वसर्ग
अपिः पदा अपिः पदार्थ संभावनान्वसर्ग गर्हा समुच्चयेषु अधिरीश्वरे विभाषा कृञि लफ् परस्मै पदं तङ्गाणावात्मने पदं तिङ्गस्त्रीणि त्रीणि प्रथम मध्यमोत्तमाः तान् एकवचन द्विवचन बहुवचनान्येकशः सुपः विभक्तिश्च युष्मदुपपदे समानाधिकरणे स्थानिन्यपि मध्यमः प्रहासे च मन्योपपदे मन्यतेरुत्तम एकवच्च रुत्तम एकवच्च अस्मद्युत्तमः अस्मद्युत्तमः शेषे प्रथमः परसन्निकर्षः संहिता विरामोऽवसानम् आकडाराद् बहुश अनुप्रतिगृण ऊर्यादि छन्दसि तिङ्गो दश इति पाणिनीयसूत्रपाठे प्रथमाध्याये चतुर्थः पादः। वेरी गुड। अग्रे किं कुर्मः? वी विल गो टू द्वितीयाध्याये प्रथमः पादः। So people who can tell Dvitiyadhyaya Prathama Pada, please lift your hand. Those who have got chance, please don't lift your hand. Those who have already got chance, please don't lift your hand. Sampurnam. महोदय नमस्कारः महोदय। द्वितीये अस्तु एकनिमिषं पुस्तकं स्वीकरोमि। अथ अष्टाध्याये पाणिनीय द्वितीयाध्याये प्रथमपादः समर्थपदविधिः सुवामन्त्रिते पराङ्गवत् स्वरे प्राक्कठारान्तसमासः सख सुपा अव्ययी भावः अव्ययं विभक्ति समीप संवृत्ति विरुत्त्यर्था भावत्यया सम्प्रति शब्द प्रादुर्भाव पश्चात्यथानुपूर्व्य यौहपत्य सादृश्य सम्प्रति साकल्यान्त वचनेषु यथा असादृश्ये यथा सादृश्ये क्षम्यतां महोदय यथा सादृश्ये यावदवधारणे सुप्रतीना मात्रार्थे अक्षश्लाघा संख्यागा परिणा विभाषा पुनः वदतु अक्षश्लाघा संख्यागा परिणा विभाषा उपपरिव बहिरञ्चवः अपपरि क्षम्यतां महोदय सारी अपपरि बहिरञ्चवः पंचम्या आङ् मर्यादाभिद्योः लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत् समय यस्य छायामख दिष्टत् कुप्रवृत्तीनि च पारे मध्ये षष्ट्या वा संख्यावंशयेन नदीभिः च अन्यपदार्थे च संज्ञायां तत्पुरुषः द्विगुच्छ द्वितीयाश्रितातीत। धन्यवादः महोदय। धन्यवादः। के वार्णीश्वरी। नमस्ते महोदय। द्वितीयाश्रितातीत।
तत्पुरुषः तत्पुरुषः ओके अन्यपदार्थे च संज्ञायां तत्पुरुषः दिहु च द्वितीया द्विगुश्च दिहुश्च द्विगुश्च दिहुक्ष द्विगुल द्विगु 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 द्विगुश्च द्वितीया श्रुतातीतपतीत गताद्यस्तप्राप्तापन्नैः स्वयं स्वयं नेच् स्वयं तेन कट्टाशेपि कट्वाक्षेपे सामि कालः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमानोऽर्थकलह निपुणमिश्रशल्यक्ष्णैः श्लक्ष्णैः कर्तृकरणे कृता बहुलम् कृत्स्यैरतिकार्तवचने अन्नेन व्यञ्जनं भक्ष्येन मिश्रीकरणं चतुर्थी तदर्थार्धबलिहितसुखरक्षितैः पञ्चमी भयेन अपेधा पत्रस्तैरल्पशः स्तोकान्तिकतुरार्तकुञ्जराणि कृत्राणि चेह तेन सप्तमी शौण्डैः सिद्धशुष्कबन्धैक्ष धन्यवादः राघवेन्द्र राव महोदय नमस्ते महोदय सिद्धशुष्कपक्वबन्धैश्च ध्वांक्षेण क्षेपे कृत्यैर्णे संज्ञायां तेनाहोरात्रावयवाः तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैकसर्वजरत्पुराण नवकेवलाः समानाधिकरणेन दिक्संख्ये संज्ञायां तद्धितार्थोत्तरपदसमाहारे च संख्यापूर्वोद्विगुः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्यप्रयोगे उपमितं व्याघ्रादिभिः सामान्याप्रयोगे विशेषणं विशेष्येण बहुलं पूर्वापरप्रथमचरमजघन्यं समानमध्यमध्यमवीराश्च श्रेण्यादयः कृतादिभिः तेन विशिष्टेनानै सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः वृन्दारकनागकुञ्जरैः पूज्यमानं कतरकतमौजातिपरिप्रश्ने किं क्षेपे पोटायुवतिस्तोका कतिपयगृष्टिधेनुवशावेहद्बष्कयणी प्रवक्तृश्रोत्रियाध्यापक
धूर्तैर्जातिः प्रशंसावचनैश्च युवा खलति पलितवलिनजरतीभिः कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च समर्थान्यपदार्थे च सिद्धशुष्कसन्महद्वादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः। उत्तमं महोदय, सम्यक् उक्तम्। And Bhagini, do you want to chant? Yeah, I couldn't hear you. Do you want to chant? Yes. Please start. Okay. Samartha padavidhihi subha mantrite parangvat sware prakadarat samasah sah supa avyayi bhavah. Okay. Oh. The long sutra. Yeah. Avyayam vibhakti samipa samriddhi vyudhyartha bhavatyaya samprati shabda. Oh, it got smaller. Prati shabda pradurbhava panchadya thanu purvya yoga padya sadrishya sampatti sakalyanta vachaneshu यथा सादृश्ये यावदवधारणे सुप्रतिना मात्रार्थे अक्षशलाकां संख्याः परिणा विभाषा अपपरिबहिरञ्चवः पंचम्या आङ् मर्यादाभिविध्योः which one? Okay. लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य चायामः तिष्ठद्गुप्रभृतीनि च परे मध्ये षष्ठ्ये पारे मध्ये षष्ठ्या it jumps, the image jumps. पारे मध्ये षष्ठ्या वा संख्या वंशेन नदीभिश्च अन्यपदार्थे च संज्ञायां तत्पुरुषः द्विगुश्च द्वितीयाश्रितातितपतितगतात्यस्तप्राप्तापत्रैः प्राप्तापन्नैः स्वयंक्तेन खट्वाक्षेपे सामि कालाः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमोनार्थकलहनिपुण मिश्रश्लक्ष्णैः कर्तृकरणे कृता बहुलं कृत्यैरधिकार्थवचने अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः पंचमी भयेन अपोतापोढमुक्तपतितापन्नस्तैरल्पशः पुनः वदतु। अपेतापोढ Okay. अपेतापोढमुक्तपतितापत्रस्तैरल्पशः. Very good. स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन सप्तमी शौण्डैः सिद्धशुष्कपक्वबन्धैश्च
ध्वाङ्क्षेण क्षेपे कृत्यैर्ऋणे संज्ञायाम क्तेनाहोरात्रावयवाः तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैकसर्वजरत्पुराणनवकैवलाः समानाधिकरणेन नवकेवलाः नवकैवलाः if not say Oh, I said नवकेवलाः पूर्वकालैकसर्वजरत्पुराणनवकेवलाः समानाधिकरणेन दिक्संख्ये संज्ञायाम् तद्धितार्थोत्परपदसमाहारे च संख्या पूर्वो द्विगुः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्या प्रयोगे विशेषणं विशेष्येन बहुलं पूर्वापरप्रथमचरमजघन्यसमानमध्यमध्यमविराश्च पुनः मध्यमवीराश्च पूर्वापरप्रथमचरमजघन्यसमानमध्यमध्यमवीराश्च वेरी गुड श्रेण्यादयः कृतादिभिः क्तेन नैविशिष्ठेनानै सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः वृन्दारकनागकूञ्जरैः पूज्यमानं कतरकतमौ जातिपरिप्रश्ने किङ्क्षेपे पोटा युवतिस्तोककतिपयगृष्टिधेनुवशावेहद्वष्कयणी प्रवत्कृश्रोत्रियाध्यापकधूर्तैजातिः पुनः वदतु पोटा युवतिस्तोक पोटा युवतिस्तोककतिपयगृष्टिधेनुवशावेहत् बष्कयणी प्रवक्तृश्रोत्रियाध्यापकधूर्तैर्जातिः excellent very good प्रशंसावचनैश्च युवा खलति पलितवलिन जरतीभिः कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च समर्थः अन्यपदार्थे च सिद्धशुष्कसन्महद्वादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये I can't see द्वितीयाध्याये I can't see okay द्वितीयाध्याये प्रथमः पादः very good भगिनी उत्तमरीत्या उक्तवती you told very well thank you slowly your pronunciation is improving very good thank you so last person for today Vanaja Bhagini नमस्कारः महोदय नमस्कारः can I will have you by hearted the sutras न महोदय दृष्ट्वा वदति वा अस्तु समर्थः पदविधिः वदतु
समर्थः पदविधिः शुभामन्त्रिते पराङ्गवत्स्वरे प्राक् कडारात् समासः सः सुपा अव्ययीभावः अव्ययं विभक्ति अव्ययं विभक्ति समीप समृद्धि वृद्धि वृद्ध्यार्थभावात् वृद्ध्यर्थाभावात्यया वृद्ध्यर्थाभावाद्या सम्प्रति शब्द प्रादुर्भाव पूर्व्यर्योगपद्य व्योगपद्य सादृश्य संपत्ति साकर्यान्तवचनेषु यथा सादृश्ये यावदावधारणे सुप्रतिना मात्रार्थे अक्षशलाका संख्यापरिणा विभाषा। धन्यवादः महोदय। इतोपि अभ्यासः करणीयः। अस्तु महोदय। So for all of you, I would like to tell you one point. First thing is the way the teaching happens in the class. In the WhatsApp group, many people are asking and many people are writing. So there will be, as per the classes that we are conducting, there will be four classes of teaching. In the first class, if the sutra has more than say 25 letters, then we will 20 letters, we will split the sutra. Up to 10 letters is one pada. 8 words, 8 letters in a word, we should be able to grasp. So normally, if you take today's class, what we did, this is how we normally teach, and we have been teaching like this. Suppose Purva Paradharottaramekadaishinaikadhikarane. Like this, I won't teach in the first class. Now, if you don't come for the first class and you are coming in the second class, then it will be difficult for you. When I teach for the first time, I will definitely teach like Purva Paradharottaram, because when I tell Adhara and Uttara, sometimes the Sandhi will be missed. That is why I will try to finish the Sandhi. So 1, 2 letters plus 3 letters plus 4, 3 plus so 6, 8 to 9, 10 letters we cover, depending on the word, etc. So this is how Hari Om Suyateva. This is how we teach the first day. On the first day, second day it will be quickly. We will see if we can quickly join those words and tell the sutra fully as far as possible for smaller sutras. For larger sutras, we will break and teach. In the third instance, only we will focus on the larger sutra. All the other sutras we will tell only fully only. The third instance, the larger sutra we will break into 2 or 3. In the fourth instance, larger sutra also we will tell fully. You can break and tell practice. So we have only 4 classes to teach. After 4 classes, it will be only practice. So in the practice also, 20 sutras per day is what somebody has written in the group. It very nicely they have done. In the whole world learns Ashtadhyayi in this method only. That is 20 sutras. That is why they have given the 20, 20, 20. So if suppose you can take 15 minutes to by heart 20 sutras, or learn or practice 20 sutras, or 20 minutes, half an hour, depending on your ability to read Devanagari or to listen to the audio and repeat. So you can take, I think you should spend about half an hour daily doing Parayana of Ashtadhyayi. Spend half an hour
if you, as and when you keep on mastering, you will be able to tell sometimes 2 padas in half an hour, sometimes 3 padas fast. When you are already by hearted and all the words are there, you can tell fast. So Nitya Parayana is one of the most effective method. We have something called a Saptaha Ashtadhyayi Parayana. So in a Saptaha, we finish all the 8 chapters. First day 1 and 2, second day 3, 4, 5, like that 8 chapters we finish off. So first day we do 2 adhyaya as per the. So like this we have different Parayana schemes also. After we by heart to retain in our brain, we have to do Parayana. If you by heart and don't do Parayanam, Avriti, that is Avriti, you will forget what you have by hearted. So this is one technique all of you do in 20 sutras, in 20 sutras, and do Nitya Parayanam. And hear to the audio. Many times when I am telling, there will be some internet problem, or there be internet problem from your side. All the words would not have been heard properly. So use the audio definitely and practice as per that. Please purchase the audio from Vyoma site, Ashtadhyayi audio, and Dr. Nagendra Pavan and Dr. Vinayak Rajat Bhatt, very great scholars of Vyakarana, and all of us have in the studio. We have done the recording in the year 2013 or 14. Even today, that the Ashtadhyayi chanting by Dr. Nagendra Pavan and Dr. Vinayak Rajat is the best audio available. This is not, I am not telling because we have done it. It is because Bhagavan has made us do it. So I think all of you must purchase the audio and start by hearting, hearing, listening. So first attend class, all the 4 classes where you learn. Whenever possible, attend the class and listen to others. Practice through the audio. Then, if you know Devanagari, and if you want to remember, another method is to write and practice. See Anne Bagini, how she is telling. Like that, if you can, she writes and practices the sutra. She writes a lot of things. So you can write and practice. That is also one of the way to master the sutras. Of course, if you have somebody who is a friend and who is also learning, you both can sync up, and you can tell 20 sutras, he will listen. Another person can tell 20 sutras, you can help each other. So all these techniques can be done, and Avarti has to be done. If you have any questions, you may ask. I have not asked, I have not given chances for asking questions. So if I'll just lower all the attendees' hands. If you have any question, please raise the hand. Girvani, वदतु भगिनि। अहं किञ्चित् कालानन्तरम् अहं समूहे प्रविष्टवती। अहं वाट्साप् समूहे न अस्मि। चिन्ता नास्ति, कक्षायाम् अस्ति वा भवती? आमां, कक्षायां लिङ्क् द्वारा अहम् आगतवती। वाट्साप् समूहे किमपि न भवति। वयं अष्टाध्यायी वाट्साप् समूहे परस्परम् एते सर्वे चर्चां कुर्वन्ति। Each of them tell how many adhyayas they have by hearted, etc. Okay. And some of them share their views on how they are by hearted, how they are doing it. Because this doesn't have any meaning, we are just doing. I don't normally, I see the messages, but I don't reply. Okay. धन्यवाद. If you attend the class, it is enough. Any other questions by anybody? Please keep up the work, keep up the good work. Even on a Margashirsha Masa, this weekend, holidays, etc. 35 people are there to study Ashtadhyayi. We are in the most fortunate place. I congratulate all of you. We continue the learning.
and we keep up the learning. We aim to finish the 2 adhyayas by the end of January. I think we will be able to finish practice and the teaching, etc. In the month of February, we will have the exam. Once everybody is comfortable. But first we will have Amarakosha oral exam. Those who are in Amarakosha and Ashtadhyayi both. First we will finish Amarakosha. Then we will go for Ashtadhyayi. Ashtadhyayi, by the time we take the exam of the 2 adhyayas, it will be there. It will take about February 15th upari gachati iti chintayami. धन्यवादाः. लोकाः समस्ताः सुखिनो भवन्तु.